वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणिविनायको। नमः सर्वेभ्यः। दक्षिणवङ्ग संस्कृतभारत्याः विद्वत्परिषदा कविकुलललामभूतं कालिदासमनुस्मृत्य अस्ति कश्चिद् वाग्विशेषः इत्याख्यः विमर्शः समायोजितः। एतादृशं महत् विद्यायज्ञम् आयोजितवद्भ्यः संयोजकेभ्यः नैके धन्यवादाः। अस्मिन् महति यज्ञे आह्वानं प्राप्तम् इति आत्मानं धन्यं मन्ये। अस्ति कश्चिद् वाग्विशेषः इति वचनेन महाकवेः काव्यत्रयं बुध्यते। अस्ति इत्यनेन अस्त्युत्तरस्याम् इत्यादिना प्रारब्धस्य कुमारसम्भवस्य, कश्चिद् इत्यनेन कश्चित् कान्ता विरहगुरुणा इति मेघदूतस्य, वाग्विशेषः इत्यनेन च वागर्थाविव इत्यादिना प्रारब्धस्य रघुवंशस्य ग्रहणम्। तत्र आद्ययोः अर्थात् कुमारसम्भव मेघदूतयोः व्याख्यानं विद्वद्भिः विहितमेव। अधुना क्रमप्राप्तं रघुवंशं वर्ण्यते। तत्र चतुर्थशतकीयः कविकुलचूडामणिः कालिदासः 7 काव्यरत्नानि प्रणीतवान्। तत्र रघुवंशं कुमारसम्भवम् इति 2 महाकाव्ये, मेघदूतं ऋतुसंहारम् इति 2 खण्डकाव्ये, अभिज्ञानशाकुन्तलं विक्रमोर्वशीयं मालविकाग्निमित्रम् इति 3 नाटकानि। एतानि भवन्ति महाकवेः 7 काव्यरत्नानि। एतावता इदं ज्ञातं यत् रघुवंशं महाकाव्यम् अस्ति। तत्र सर्वं काव्यं महाकाव्यं न भवति। महाकाव्यमिति पारिभाषिकः शब्दः भवति। तर्हि कीदृशं काव्यं महाकाव्यम् इति आकाङ्क्षायां साहित्यदर्पणादि अलङ्कारग्रन्थेषु महाकाव्यस्य कानि वैशिष्ट्यानि भवन्ति, यानि वैशिष्ट्यानि भवन्ति चेदेव महाकाव्यपदवाच्यं भवति। तत्र तानि वैशिष्ट्यानि संक्षेपेण अत्र उपस्थाप्यते। तत्र प्रथमं वैशिष्ट्यं भवति महाकाव्यं सर्गबन्धः भवेत्। नाम महाकाव्यं सर्गेण विभक्तं भवेत्। अत्र रघुवंशे 29 सर्गाः सन्ति। अत्र द्रष्टुं शक्नुवन्ति, अत्र 29 सर्गाः सन्ति। तर्हि अत्र इदं महाकाव्यं सर्गबन्धः अस्ति इति सिद्धम्। अतः प्रथमं वैशिष्ट्यं सम्यक् अन्वेति। द्वितीयं वैशिष्ट्यमस्ति महाकाव्यस्य नायकः धीरदात्तगुणान्वितः सद्वंशः क्षत्रियः एकः अथवा बहवः भवितुमर्हन्ति। अस्य महाकाव्यस्य नाम रघुवंशस्य दिलीपः, रघुः, अजः, दशरथः, रामः इत्यादयः बहवः नायकाः अत्र सन्ति। अतः अत्र द्वितीयमपि वैशिष्ट्यं सम्यक् समन्वयति। तृतीयं वैशिष्ट्यमस्ति यत् अस्य महाकाव्यस्य रसः अस्ति शृङ्गारः। तत्र नियमः अस्ति यत् महाकाव्यानां शृङ्गारवीरशान्तेषु एकः कश्चन अङ्गिरसः भवेत्। नाम एतेषु कश्चन एव मुख्यः रसः स्यात्। अस्य च शृङ्गाररसः। अतः तृतीयमपि वैशिष्ट्यं सम्यक् अन्वेति। चतुर्थं वैशिष्ट्यमस्ति एतादृशस्य काव्यस्य वृत्तम् इतिहासोद्भवं स्यात्। अस्य रघुवंशस्य वृत्तं रामायणाश्रितमस्ति। अतः इदम् इतिहासाश्रितमस्ति इत्यतः इदमपि लक्षणं सम्यक् अन्वेति। अनन्तरमस्ति चतुर्वर्गवर्णनं भवेत्। चतुर्वर्गः नाम धर्मः, अर्थः, कामः, मोक्षः इति पुरुषार्थचतुष्टयम् उच्यते। अस्मिन् महाकाव्ये एतेषां वर्णनमपि वर्तते।
पुनः फलरूपेण मोक्षस्य च वर्णनं तत्र तत्र विद्यते। अतः इदमपि लक्षणम् अन्वेति। अपरं वैशिष्ट्यमस्ति एतादृशस्य काव्यस्य प्रारम्भः नमस्कारात्मक चरणेन अथवा आशीर्वादात्मक मंगलाचरणेन वा भवेत्। अस्य महाकाव्यस्य च प्रारम्भः पार्वती परमेश्वरयोः वन्दनेन जातः अस्ति। अग्रे वयं पठामः वागर्थाविव सम्पृक्तौ अनन्तरं जगतः पितरौ वन्दे पार्वती परमेश्वर इति श्लोकः अस्ति, पठामः। तदानीं द्रष्टुं शक्नुमः यत् देवता नमस्कारात्मक मंगलाचरणेन अस्य काव्यस्य प्रारम्भः जातः अस्ति। अतः इदमपि लक्षणं सम्यक् अन्वेति। अपरं वैशिष्ट्यमस्ति यत् अत्र सर्गाः अष्टाधिकाः अवश्यं भवेयुः। अत्र च 29 सर्गाः सन्ति, अतः तल्लक्षणमपि अन्वेति। अपरमेकं वैशिष्ट्यमस्ति यत् स्वर्गे श्लोकाः बहु न्यूनाः अपि न स्युः, अत्यधिकाः अपि न स्युः। तत्र उच्यते नातिदीर्घः नातिस्वल्पः, नाम 10 श्लोकाः 10 श्लोकैः कश्चन सर्गः अथवा 500 श्लोकैः कश्चन सर्गः एवं न भवेत्, कश्चन मध्यमार्गः अवलम्बनीयः। अत्र रघुवंशमहाकाव्यस्य प्रथमे सर्गे 95 श्लोकाः सन्ति। अतः न अत्यधिकः श्लोकः न अतिस्वल्पः श्लोकः। अतः इदमपि लक्षणम् अन्वेति। अन्यद् वैशिष्ट्यमस्ति यत् सर्गे मुख्यं यत् छन्दः भवेत् तस्य प्रयोगः सर्गान्तश्लोके न करणीयः। अयमपि विभागः रघुवंशे लक्ष्यते। यथा रघुवंशे प्रथमसर्गे मुख्यतः अनुष्टुप् छन्दः दृश्यते, सर्गान्ते च प्रहर्षिणी छन्दसा रचितः श्लोकः दृश्यते इत्यपि वैशिष्ट्यं सम्यक् अन्वितमस्ति। अनन्तरमेकं वैशिष्ट्यमस्ति सर्गान्ते यः श्लोकः भवेत् तेन भाविकथायाः सूचनं भवेत्। रघुवंशस्य प्रथमसर्गस्य अन्ते निर्दिष्टं कुलपतिना इत्यादिना यः श्लोकः वर्तते तेन आगामिनि सर्गे दिलीपसुदक्षिणयोः नन्दिनी सेवापरायणता द्योत्यते। अनेन भाविकथा सूचिता भवति। अपरमस्ति अत्र सर्गादीनां नामकरणं भवेत् तदपि अत्र दृश्यते। यथा प्रथमसर्गस्य नाम अस्ति वसिष्ठाश्रमाभिगमनः इति। पुनः एतादृशस्य काव्यस्य नामकरणं नायकानुसारेण अथवा नायकेतरनामानुसारेण वा भवेत्। अस्य महाकाव्यस्य नामकरणं किमस्ति? रघुवंशमिति नामकरणमस्ति। अधुना रघुवंशमिति कथं लब्धं? रघोः वंशः रघुवंशः, तम् अधिकृत्य कृतं काव्यं रघुवंशम्। अधुना अत्र प्रश्नः भवति रघुवंशम् इति किमर्थं तथा नामकरणं? यतोहि कालिदासेन ये राजानः अत्र वर्णिताः तेषु प्रथमः अस्ति दिलीपः। तर्हि दिलीपवंशम् इति वक्तव्यमासीत्। यदि उच्यते प्राधान्येन रघुवंशम् इत्युच्यते तर्हि तत्र आक्षेपः भवति प्राधान्येन तु रघुवंशमहाकाव्ये रामः वर्ण्यते। तत्र श्रीरामस्य वर्णनाय 7 सर्गाः तत्र स्वीकृताः सन्ति। तर्हि 7 सर्गेषु रामस्य वर्णनमस्ति। तर्हि प्राधान्येन रामः वर्ण्यते, अतः रामवंशमिति नामकरणम् अपेक्षितमासीत् खलु। तर्हि किमर्थं रघुवंशमिति नाम? तत्र एवं मन्ये यत् आदिकविना वाल्मीकिना बहुधा रामायणे रघुवंशम् इति उच्यते। तत् यथा बालकाण्डे रघुवंशस्य चरितं चकार भगवान् मुनिः रघुवंशस्य, तर्हि रघुवंशमिति नामग्रहणं वाल्मीकिना कृतम्। अतः तम् आदिकविमनुसृत्य कालिदासेन अस्य काव्यस्य रघुवंशमिति नामकरणं कृतम् इति भावये। अस्मिन् महाकाव्ये 29 राजानः वर्णिताः सन्ति। के च ते राजानः?
तत्र उच्यते दिलीपः, रघुः, अजः, दशरथः, रामः इत्येवं क्रमेण। अत्र कोष्ठके संख्या दत्ता अस्ति। किमर्थमिति चेत् कोष्ठके या संख्या वर्तते सा संख्या कस्मिन् सर्गे कः राजा वर्णितः इति सूच्यते। यथा प्रथमद्वितीययोः सर्गयोः दिलीपः वर्ण्यते, तृतीयचतुर्थयोः तृतीयचतुर्थपञ्चमेषु रघुः वर्ण्यते, षष्ठ सप्तम अष्टमेषु अजः वर्ण्यते, नवम सर्गे दशरथः वर्ण्यते, दशम एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश सर्गेषु रामः वर्ण्यते, षोडश सर्गे कुशः वर्ण्यते, सप्तदशे अतिथिः, निषधः, नलः, नभः, पुण्डरीकः, क्षेमधन्वा, देवानीकः, अहिनगुः, पार्यात्रः, शीलः, उन्नाभः, वज्रनाभः, शङ्खणः, ऋषिताश्वः, विश्वसहः, हिरण्यनाभः, कौसल्यः, ब्रह्मिष्ठः, पुत्रः, पुष्यः, ध्रुवसिद्धिः, सुदर्शनः इमे राजानः अष्टादश सर्गे वर्ण्यन्ते। अन्तिमे च सर्गे राज्ञः अग्निवर्णस्य वर्णनं विद्यते। एवं ऊनविंशति सर्गेषु 29 राजानः वर्ण्यन्ते इति वयं ज्ञातुं शक्नुमः। तत्र रघुवंशस्य प्रथमसर्गस्य 10 श्लोकान् वयमद्य पठामः। तर्हि तत्र रघुवंशस्य प्रथमसर्गे कः विषयः वर्णितः अस्ति अथवा तस्य किं वैशिष्ट्यम् इति अत्र पर्यालोच्यते। तत्र प्रथमः सर्गः। सर्गेऽस्मिन् 95 श्लोकाः सन्ति। अस्मिन् प्रथमे सर्गे कति श्लोकाः सन्ति? 95 श्लोकाः सन्ति। अनन्तरम् अत्र किं किं वर्णितमस्ति? कालिदासस्य विनम्रता प्रदर्शनमस्ति, रघुवंशीयानां गुणनिरूपणमस्ति, नाम रघुवंशीयाः ये नृपाः सन्ति तेषां गुणाः कीदृशाः आसन् ते अत्र निरूप्यन्ते। रघुवंशीयस्य महाराज दिलीपस्य चरित्रवर्णनं, सन्तानाभावात् भार्यया सुदक्षिणया सह वसिष्ठाश्रमगमनं, सन्तानलाभस्य प्रतिबन्धः, तस्य परिहारश्च सर्गस्यास्य प्रतिपाद्य विषयः। तर्हि अस्मिन् सर्गे इमे विषयाः वर्ण्यन्ते। तत्र अस्य सर्गस्य नाम भवति वसिष्ठाश्रमाभिगमनः इति। अत्र इदमेकं ध्येयमस्ति यत् वसिष्ठ इत्यत्र षकारघटितप्रयोगोऽपि अवलोक्यते, नाम दन्त्यसकारघटितोऽपि प्रयोगः अवलोक्यते, तालव्यषकारघटितः प्रयोगः अपि दृश्यते। उभयमपि साधु इति द्रष्टव्यमस्ति। तर्हि एवं प्रथमसर्गस्य प्रतिपाद्य विषयः अस्ति। अधुना वयं विषयं प्रविशामः। तत्र रघुवंशस्य नैके टीकाकाराः सन्ति। प्रायेण 30 टीकाः अस्य महाकाव्यस्य लभ्यन्ते इति इतिहासकाराः वदन्ति। तेषु मुख्यः भवति मल्लिनाथः। मल्लिनाथेन प्रणीता टीका भवति सञ्जीवनी टीका। इयं टीका रघुवंशकाले अवश्यं पठनीया। यथा संभवं संस्कृतकाव्यपठनकाले संस्कृतटीका एव पठनीया। कुतः इति चेत् तत्र स्वल्पवाचा बहु विस्तरं वर्णयति। यदा वयं भाषाटीकाः पठामः तदानीं बहु पठनीयं भवति, परन्तु संस्कृतटीकाः तत्र बहु स्वल्पाः भवन्ति, नाम आकारेण लघु भवति। तेन अस्माकं श्रमलाघवमपि भवति, पुनः अस्माकं ज्ञानमपि वर्धते। तेन भाषाज्ञानमपि अस्माकं शनैः शनैः वर्धते। तत्र शनैः शनैः वर्धते। तत्र मल्लिनाथः सञ्जीवनीटीकायाः प्रारम्भे कालिदासः किमर्थम् अस्य काव्यस्य लेखने प्रवृत्तः अभूत् इति निरूपयति। सः मम्मटाचार्यस्य वचनम् उद्धृत्य कथयति यत् तत्र 6 काव्यप्रयोजनानि भवन्ति।
नाम काव्यलेखने प्रवृत्तिः किमर्थं तर्हि तत्र 6 प्रयोजनानि सन्ति। तत्र मम्मटस्य वचनमित्थमस्ति काव्यं यशसि अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंविततयोपदेशयुजे इति। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंविततयोपदेशयुजे। प्रथमं प्रयोजनं प्रतिपादयति काव्यं यशसे, यशो लाभाय काव्यं। तर्हि यशो लाभो मे स्यात् एतदर्थं काव्यं रचयति कविः। द्वितीयं प्रयोजनमस्ति अर्थकृते, अर्थलाभस्य। यशोलाभः काव्यस्य प्रत्यक्षसिद्धं, यथा रवीन्द्रनाथादीनां तैः काव्यं प्रणीतम्, अधुनापि ते जीविताः सन्ति यशस्शरीरेण। अर्थकृते अर्थलाभाय काव्यं प्रणीयते। अर्थलाभोऽपि यदा कवयः काव्यं रचयन्ति अनन्तरं राज्ञः ते पारितोषिकरूपेण धनं प्राप्नुवन्ति। यथा श्रीहर्षादेः धावक नामकः कविः धनं लब्धवान् आसीत् इति परम्परया श्रूयते। तृतीयं प्रयोजनमस्ति व्यवहारविदे। व्यवहारविदे नाम व्यवहारज्ञानाय काव्यं रचनीयं। नाम काव्यं पठित्वा ये सुकुमारमतयः बालाः तेषां व्यवहारज्ञानं यथा स्पष्टं स्यात्। कीदृशं व्यवहारज्ञानं? रामादिवत् प्रवर्तितव्यं न रावणादिवत्। रामादिवत् प्रवर्तितव्यं नाम रामादिवत् प्रवर्तितव्यम् इत्युक्ते पितृआज्ञापरिपालनं, सत्यवचनम्, एतत् सर्वमस्ति रामादिवत् प्रवर्तितव्यं। रावणादिवत् न प्रवर्तितव्यम् इत्युक्ते परभार्याहरणादिकं न करणीयं, परपीडनं न करणीयम् इत्येवं रूपं व्यवहारज्ञानं यथा बालाः लभेरन् तदर्थं काव्यं प्रणीयम् इत्यपि काव्यरचनायाः तृतीयं प्रयोजनं। शिवेतरक्षतये। शिवेतरक्षत इत्युक्ते शिवनाम मङ्गलं, शिवेतर नाम अमङ्गलम्, अमङ्गलस्य क्षतये नाम विनाशाय, अर्थात अमंगल विनाशाय अपि काव्यम अपेक्षितम्। यथा वयम् अमंगलनाशाय स्तोत्रं पठामः, स्तोत्रमपि काव्यं भवति, अतः अमंगलनाशाय अपि काव्यम् अपेक्षितम्। तर्हि अमंगलनाशः काव्यस्य चतुर्थं प्रयोजनं। पञ्चमं प्रयोजनं निरूपयति सद्यः परनिर्वृतये। सद्यः परनिर्वृतये, परनिर्वृतिः नाम आनन्दः। परमानंद प्राप्तये अपि काव्यं प्रणीयम्। परमानंद प्राप्तिः काव्यादेव भवति। काव्यपठनेन अस्माकं हृदये आनन्दः उद्भवति, अतः परमानंद प्राप्त्यर्थमपि काव्यं प्रणीयम्। तत्र काव्यानन्दः ब्रह्मानंद सहोदरः इति उद्घोषयन्ति अलङ्कारिकाः। अनन्तरं किं कथयति? कान्तासंविततया उपदेशयुजे। उपदेशदानं त्रिधा भवितुमर्हति। एकं भवति प्रभुसंवितं, द्वितीयमस्ति मित्रसंवितं, तृतीयमस्ति कान्तासंवितं। प्रभुसंवितं नाम प्रभुः आदिशति इदं करणीयम्, इदं करणीयं नाम इदं कुरु इति आदिशति प्रभुः। मित्रं किं कथयति? मित्रम् इदं क्रियते चेत् इदं भविष्यति, इदं न क्रियते चेत् इदं भविष्यति। नाम क्रियते चेत् इदम् अयं लाभः, न क्रियते चेत् इयं क्षतिः इति लाभक्षतिः अथवा सुखदुःखं बोधयति। परन्तु कान्ता किं करोति? कान्ता यत्र प्रवर्तितव्यं तस्य गुणं बोधयति, पुनः आलिङ्गनादिद्वारा तस्मिन् कार्ये एव प्रवर्तयति। तदस्ति कान्तासंवितं। तत्र वेदादिशास्त्रं भवति प्रभुसंवितं। सः किं कथयति? यदि स्वर्गमिच्छति तर्हि यज्ञं कुरु। तत्र किमपि तत्र प्रवर्तनं नास्ति, नाम तत्र विनयेन अथवा प्रणयेन तथा प्रवर्तनं न करोति, केवलम् आदिशति, यदि इच्छति तर्हि कुरु। इदमस्ति वेदादिशास्त्रं। पुराणं किं कथयति? यदि भवान् यज्ञं करोति तर्हि इमानि फलानि लभ्यन्ते,
यदि न कुर्वन्ति तर्हि इमानि फलानि न लभ्यन्ते तर्हि एवं वर्ण्यते। तत्र किं प्रयोजनं नास्ति, किं फलं लभ्यते किं न लभ्यते इत्येतत् सर्वं बोधयित्वा निवर्तते, न प्रवर्तयति फलं। परन्तु कान्ता किं करोति, आलिङ्गनादिना तम् उद्बोधयति, तस्मिन् कार्ये तं प्रवर्तयति। तादृशमस्ति काव्यं, सरसतया अस्मान् सद्वस्तूनि प्रवर्तयति। तर्हि एतानि सन्ति काव्यस्य 6 प्रयोजनानि। एतेषां प्रयोजनानाम् अपेक्षा अस्ति, अतः एतानि प्रयोजनानि पश्यन् कालिदासः रघुवंश महाकाव्यरचने प्रवर्तते इति मलिनाथस्य आशयः। तत्र रघुवंशस्य प्रारम्भः अनेन श्लोकेन भवति। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि काव्यम् अनेकश्रेयसाधकमस्ति, अतः काव्यप्रणयने प्रवृत्तः कालिदासः अनेन श्लोकेन मङ्गलाचरणं करोति। किमस्ति, वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तत्र कवयः स्वभावं छन्दसा निरूपयति, अतः छन्दोनुरोधेन पदानि इतस्ततः विक्षिप्तानि भवन्ति, अतः पदानि अन्वितानि न भवन्ति। तदर्थं श्लोकस्य आदौ अन्वयः करणीयः भवति। तर्हि अस्य श्लोकस्यापि पदानि इतस्ततः सन्ति, तानि सम्यक् क्रमेण संस्थाप्य अन्वयं पश्यामः। अस्य श्लोकस्य कः अन्वयः तर्हि उच्यते, अत्र क्रियापदं किमस्ति, वन्दे। तर्हि आदौ वन्दे इति पदं स्वीकुर्मः। वन्दे किं वन्दे, पार्वती परमेश्वरौ वन्दे, पार्वती परमेश्वरौ वन्दे। तर्हि पार्वती परमेश्वरौ वन्दे किमर्थं वन्दे, तर्हि तत्र उच्यते वागर्थप्रतिपत्तये वन्दे। तर्हि पार्वती परमेश्वरौ वागर्थप्रतिपत्तये वन्दे। अनन्तरमस्ति पार्वती परमेश्वरौ कौ, उच्यते जगतः पितरौ। तर्हि किं लब्धं, जगतः पितरौ पार्वती परमेश्वरौ वागर्थप्रतिपत्तये वन्दे। तो पार्वती परमेश्वरौ कीदृशौ स्तः, तर्हि तत्र उच्यते वागर्थाविव सम्पृक्तौ। तर्हि किं लब्धं, वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थप्रतिपत्तये वन्दे इति। अन्वयं पश्यतु, वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थप्रतिपत्तये वन्दे। अधुना अन्वयार्थं पश्यामः। नाम अत्र प्रयुक्तानां पदानाम् अर्थः कः अस्ति। तत्र प्रथमं किमस्ति, वागर्थाविव। वागर्थाविव इत्यस्य कः अर्थः, उच्यते शब्दार्थौ इव। वागर्थाविव नाम वागर्थौ इव, वाक् च अर्थश्च। वागर्थौ, वाक् शब्दः, अर्थः, तौ इव वागर्थौ इव इत्युक्ते शब्दार्थौ इव। सम्पृक्तौ, सम्पृक्तौ इत्यस्य अर्थः अस्ति नित्यसम्बद्धौ जगतः विश्वस्य पितरौ। पितरौ इत्युक्ते माता पितरौ, माता च पिता च, माता पितरौ अथवा पितरौ। पार्वती परमेश्वरौ अर्थात उमा महेश्वरौ वागर्थप्रतिपत्तये, वागर्थयोः प्रतिपत्त्यर्थम् उच्यते शब्दार्थ परिज्ञानाय वन्दे अभिवादये नमामि। तर्हि अहं कालिदासः किं करोमि, पार्वती परमेश्वर उमामहेश्वरौ वन्दे। तो कीदृशौ स्तः, जगतः विश्वस्य पितरौ माता पितरौ स्तः। तौ शब्दार्थौ इव नित्यसम्बद्धौ स्तः। अयमस्ति अन्वयार्थः। अस्य श्लोकस्य सरलार्थः इत्थमस्ति, वागर्थौ इव नित्यसम्बद्धौ समग्रस्य लोकस्य माता पितरौ पार्वती परमेश्वरौ शब्दार्थराशेः सम्यक् परिज्ञानाय प्रणमामि। कः प्रणमति,
महाकविः कालिदासः। तर्हि ग्रन्थादौ महाकविः कालिदासः पार्वती परमेश्वरौ प्रणमति। किमर्थं प्रणमति? वागर्थप्रतिपत्तये शब्दार्थराशेः सम्यक् परिज्ञानं यथा स्यात्। अधुना अस्य श्लोकस्य तात्पर्यार्थं पश्यामः। तर्हि कः तात्पर्यार्थः? तत्र उच्यते निर्विघ्नेन ग्रन्थसमाप्तये नमस्कारात्मकं मङ्गलाचरणम्। अयं यः श्लोकः अस्ति, वागर्थाविव सम्पृक्तो इत्यादि यः श्लोकः अस्ति, किमर्थं क्रियते? तर्हि निर्विघ्नेन ग्रन्थसमाप्तये क्रियते। अनेन श्लोकेन कविः मङ्गलम् आचरति। अस्माकं परम्परा नाम भारतीय परम्परा वर्तते, यस्य कस्यचित् कार्यस्य करणात् पूर्वं वयं मङ्गलाचरणं कुर्मः। यथा क्वचित् गमनात् पूर्वं वयम् ओम् इति उच्चारयामः अथवा श्रीदुर्गा इति मातरं स्मरामः। तर्हि अस्माकं परम्परा एव वर्तते कस्यचित् कार्यस्य करणात् पूर्वं मङ्गलाचरणम्। अस्माकं शिष्टानुमितश्रुतिः अपि वर्तते समाप्तिकामो मङ्गलम् आचरेत्। यः समाप्तिमिच्छति, यस्य कस्यचित् कार्यस्य समाप्तिमिच्छति, सः अवश्यं मङ्गलम् आचरेत्, मङ्गलाचरणं कुर्यात्। तत्र मङ्गलाचरणं त्रिविधं भवति। किं किम्? एकं भवति नमस्कारात्मकं, द्वितीयं भवति आशीर्वादात्मकं, तृतीयं भवति वस्तुनिर्देशात्मकं। तर्हि नमस्कारात्मकं मङ्गलाचरणं नाम यस्मिन् मङ्गलाचरणे देवो वा गुरु वा वन्द्यते तत् नमस्कारात्मकं मङ्गलं भवति। आशीर्वादात्मकं मङ्गलं नाम यस्मिन् मङ्गलाचरणे श्रोतॄणां कृते अथवा प्रेक्षकाणां कृते आशीर्वादः प्रदीयते तद्भवति आशीर्वादात्मकं मङ्गलाचरणं। तृतीयं भवति वस्तुनिर्देशात्मकं मङ्गलं, यस्मिन् न देववन्दनं न वा गुरुवन्दनम् अथवा आशीर्वचनमपि नास्ति, परन्तु वस्तुनिर्देशः, कथावस्तु यदस्ति तस्य निर्देशः यदि क्रियते तदपि मङ्गलाचरणम् इति गृह्यते अस्माकम् आलङ्कारिकशास्त्रपरम्परायां। तत्र नमस्कारात्मकं मङ्गलाचरणस्य उदाहरणं प्रकृतश्लोकः एव अस्ति। कुतः? अत्र साक्षात् लिखति जगतः पितरौ वन्दे न प्रणमामि कौ पार्वती परमेश्वरौ। तर्हि पार्वती परमेश्वररूपं वन्दनमत्र अस्ति, अतः इदं नमस्कारात्मकं मङ्गलाचरणम्। आशीर्वादात्मकं मङ्गलाचरणम् अभिज्ञानशकुन्तले दृश्यते। तत्र आशीर्वादः प्रदीयते प्रेक्षकाणां कृते। वस्तुनिर्देशात्मकं मङ्गलाचरणं श्रियः कुरूणामधिपस्य पालनीम् इत्यादि किरातार्जुनीय महाकाव्यस्य प्रथमे श्लोके वर्तते। एवमस्ति मङ्गलाचरणं। तर्हि अत्र पार्वती परमेश्वर वन्दनमस्ति, अतः इदं नमस्कारात्मकं मङ्गलमिति सिद्धम्। अनन्तरं किं कथयति? वागर्थौ इव सम्पृक्तौ पार्वती परमेश्वरौ वन्दे। वागर्थौ इव सम्पृक्तौ नाम वागर्थौ इव नित्यसम्बद्धौ, वाक् शब्दः अर्थः। तर्हि तयोः सम्पर्कः अथवा सम्बद्ध शब्दार्थयोः सम्पर्कः यथा नित्यः अस्ति, शब्दार्थयोः सम्पर्कः सर्वदा नित्यः भवति। यदा वयं शब्दम् उच्चारयामः शब्दे उच्चारिते अर्थप्रतिपत्तिरवश्यं भवति। यथा घटशब्दे उच्चारिते कम्बुग्रीवादिमत् पदार्थस्य बोधः अवश्यं भवति। तर्हि शब्दार्थयोः सम्बन्धः यथा नित्यः तथा उमामहेश्वरयोः पार्वती परमेश्वरयोः इत्यस्य पर्यायं कथयति। उमामहेश्वरयोः दाम्पत्यबन्धः अपि नित्यः अस्ति। तौ कीदृशौ स्तः? जगतः पितरौ। तौ जगतः पितरौ स्तः। मातुः पितुः प्रसादश्च सर्वदा पुत्रे वर्तते। तर्हि जगतः पितरौ पार्वती परमेश्वरौ तयोः प्रसादः पुत्रलक्षणे कवौ अवश्यमस्ति इति मन्तव्यम्। अतः जगतः पितरौ यौ तयोः वन्दनं क्रियते। तयोः वन्दनायाः किं फलं? तर्हि तत्र उच्यते तयोः वन्दनायाः फलं वर्तते शब्दार्थयोः सुस्पष्टं ज्ञानं
शब्द पुनः अर्थ शब्दस्य अर्थस्य च सुस्पष्टं ज्ञानम् अपेक्षते। काव्य रचनाय काव्य प्रणयनाय शब्दार्थयोः सम्यक् परिज्ञानम् अपेक्षते। तर्हि तदर्थं शिवपार्वत्योः वन्दनं किमर्थं क्रियते? तर्हि तत्र वायुपुराणे कश्चन श्लोकः वर्तते। किं वर्तते? शब्दजातमशेषं तु धत्ते सर्वस्य वल्लभा अर्थस्वरूपमखिलं धत्ते मुग्धेन्दुशेखरः। उच्यते शब्दजातमशेषं नाम वाङ्मयः शब्दस्य यत् जगत् अस्ति अशेषं संपूर्णं धत्ते सर्वस्य शिवस्य वल्लभा नाम उमा पार्वती। तर्हि शब्दसम्पत् कुत्र अस्ति? पार्वत्याम् अस्ति। तर्हि पार्वत्याः शब्दसम्पद् अस्ति। अर्थस्वरूपम् अखिलं धत्ते मुग्धेन्दुशेखरः। शिवः समग्रम् अर्थस्वरूपम् अर्थजातम् अखिलं निखिलं समग्रम् अर्थस्वरूपं धारयति कः? शिवः। अतः शब्दज्ञानार्थं अर्थज्ञानार्थं शिववन्दनं शब्दज्ञानार्थं च पार्वतीवन्दनं युज्यते एव। किमर्थं शब्दार्थो अपेक्षते? तर्हि उच्यते शब्दार्थो उत्कृष्टौ चेत् काव्यमपि उत्कृष्टं भवति। सम्यक् शब्दचयनं सम्यक् अर्थनिरूपणमेव काव्यस्य उत्कृष्टतायाः कारणं भवति। काव्यं यदि उत्कृष्टं भवति तर्हि कवेः अपि साफल्यं भवति। तर्हि उच्यते काव्यस्य उत्कृष्टता एव कवेः साफल्यम्। अतः सम्यक् शब्दचयनेन सम्यक् अर्थप्रतिपादनेन च उत्कृष्टं काव्यं स्यात्, तेन कवेः साफल्यं स्यात्। अतः कवेः प्रार्थना समुचिता अस्ति इति बोध्यम्। अनन्तरं किमस्ति? वागर्थौ इति सर्वगुरोः मगणस्य प्रयोगात् शुभलाभः। अत्र इदं पश्यतु श्लोकः कथम् आरब्धः अस्ति? वागर्थाविव सम्पृक्तो। वागर्था इत्यत्र अक्षरत्रयमस्ति। वा ग अर्था इत्येतत् त्रिषु अपि गुरुः प्रयुक्तः अस्ति। मगणः यः भवति सः सर्वगुरुः भवति। तर्हि त्रिभिः अक्षरैः गणः निर्मीयते, मगणः गुरुभिः निर्मीयते। वागर्था इत्यत्र त्रीण्यपि अक्षराणि गुरुणि सन्ति। कथं? तत्र उच्यते वा इति दीर्घमस्ति, ग यद्यपि ह्रस्वमस्ति तथापि अनन्तरं किमस्ति? रेफथकारयोः संयोगः वागर्था। तर्हि संयोगे गुरु इति सूत्रमस्ति। तर्हि गकारः किमस्ति? अत्र गुरुः अस्ति। पुनर्था अत्रापि दीर्घस्वरः अस्ति, अतः इदमपि गुरुः अस्ति। तर्हि सर्वगुरुः अस्ति। सर्वगुरोः मगणस्य प्रयोगेन शुभलाभः इति साम्प्रदायिकाः। तदुक्तं शुभदो मो भूमिमयः। शुभदो मो भूमि न शुभदः शुभं प्रददाति कः? मगणः। तर्हि मगणस्य आदौ प्रयोगेनापि कविना शुभलाभः सूच्यते। तर्हि प्रथमेन श्लोकेन मङ्गलाचरणं कवेः सम्पन्नं। तर्हि वयम् आदौ किं कृतवन्तः? श्लोकस्य अन्वयम् अवलोकितवन्तः, अनन्तरम् अन्वयार्थं ज्ञातवन्तः, अनन्तरं सरलार्थं दृष्टवन्तः, अनन्तरं तात्पर्यार्थं च अवगतवन्तः। अधुना वयं व्याकरणविमर्शं पश्यामः। श्लोकव्याख्यानस्य इयमेव शैली अस्ति। आदौ अन्वयः, अनन्तरम् अन्वयार्थः, सरलार्थः, तात्पर्यार्थः, अनन्तरं व्याकरणविमर्शः। व्याकरणविमर्शे किं प्रस्तूयते? श्लोके प्रयुक्तानां समस्तानां पदानाम् अथवा क्लिष्टानां पदानां व्युत्पत्तिनिर्णयः क्रियते। तर्हि वयमपि अधुना श्लोके प्रयुक्तानां समस्तानां पदानां विग्रहं समासं च अवलोकयामः। तत्र प्रथममेव प्रयुक्तमस्ति वागर्थाविव। वागर्थाविव इत्यत्र किमस्ति? वाक् च अर्थः च वागर्थौ इति इतरेतरयोगद्वन्द्वसमासः। वाक् च अर्थश्च इति वागर्थौ इतरेतरयोगद्वन्द्वसमासः। वागर्थौ इव इति वागर्थाविव। अत्र वागर्थौ इत्यस्य इव इत्यनेन साकं समासः। तत्र अस्माकं वार्तिकमस्ति
इवेन समासो विभक्ति अलोपश्च इवेन साकं यदा समासः भवति विभक्तेः लोपः न भवति। अतः वागर्थाविव अत्र औ इति द्वितीया तत्र वागर्थौ इव तर्हि द्वितीयायाः द्विवचने वागर्थौ इति यत् औट् प्रत्ययः तस्य लोपः न जातः, तस्य लुप् न जातं, तर्हि तदर्थमेव उक्तं वागर्थाविव। द्वितीयमस्ति वागर्थप्रतिपत्तये, इदमपि समस्तं पदं वागर्थप्रतिपत्तये। वागर्थ इत्यस्य आदौ पश्यामः वाक् च अर्थः च वागर्थो इति द्वन्द्वः पूर्ववत्। तयोः प्रतिपत्तिः न वागर्थयोः प्रतिपत्तिः वागर्थप्रतिपत्तिः इति षष्ठी तत्पुरुषः, तस्यै नाम चतुर्थी एकवचने वागर्थप्रतिपत्तये इति द्वितीयस्य पदस्य दृष्टवन्तः। तृतीयमस्ति पितरौ, माता च पिता च पितरौ इति एकशेषः। चतुर्थमस्ति पार्वती परमेश्वरौ, परमः च असौ ईश्वरः च इति परमेश्वरः कर्मधारय समासः। परमश्चासौ ईश्वरश्चेति इति परमेश्वरः इति कर्मधारय समासः। अनन्तरं पार्वती परमेश्वर इत्यनयोः द्वन्द्वः। पार्वती च परमेश्वरश्च पार्वती परमेश्वरौ इति इतरेतरयोगद्वन्द्वसमासः। एवं वयं समस्तानां पदानां विग्रहं समासञ्च अवलोकितवन्तः। अधुना श्लोके किं छन्दः प्रयुक्तं, कश्च अलङ्कारः वर्तते इति अवलोकयामः। अस्मिन् श्लोके अनुष्टुप् छन्दः वर्तते। अलङ्कारश्च उपमा अलङ्कारः। उपमालङ्कारे तत्र भागचतुष्टयम् अवश्यं ज्ञेयं। किं किम्? उपमानम्, उपमेयं, सादृश्यवाचकशब्दः, साधारणधर्मः। स्तम्भचतुष्टयमस्ति उपमालङ्कारस्य। उपमानम्, उपमेयं, सादृश्यवाचकशब्दः, साधारणधर्मः। अत्र उपमानम् इत्युक्ते येन साकं सादृश्यमुच्यते तत् उपमानं भवति। यस्य सादृश्यं वर्णते तत् उपमेयम् इत्युच्यते। सादृश्यवाचकः शब्दः भवति इव प्रभृतयः, इव, यथा इत्यादयः शब्दाः। साधारणधर्मः नाम यद् उपमेयेपि यत् तिष्ठति उपमानेपि यत् तिष्ठति। यथा मुखं चन्द्रः इव, मुखं चन्द्रः इव। अत्र केन साकं सादृश्यं वर्ण्यते? चन्द्रेण साकं। कस्य वर्णनं क्रियते? मुखस्य। तर्हि चन्द्रस्य इव मुखं, चन्द्रः इव मुखं नाम चन्द्रस्य इव। तर्हि चन्द्रः अस्ति उपमानं, मुखमस्ति उपमेयं। सादृश्यवाचकः शब्दः अस्ति इवः। चन्द्रः इव मुखं सुन्दरं, सुन्दरमस्ति साधारणधर्मः। साधारणधर्मः इत्युक्ते यत् उभयत्रापि तिष्ठति, उपमानेपि तिष्ठति उपमेयेपि तिष्ठति। मुखमपि सुन्दरं, चन्द्रः अपि सुन्दरः। तर्हि सौन्दर्यरूपधर्मः उभयत्र वर्तते, अतः इदं साधारणधर्मः इत्युच्यते। प्रकृतेपि वागर्थौ इव सम्पृक्तौ पार्वती परमेश्वरौ। तर्हि पार्वती परमेश्वरौ कीदृशौ? वागर्थौ इव सम्पृक्तौ। तर्हि वागर्थौ इति उपमानम्, इव इति सादृश्यवाचकः शब्दः, पार्वती परमेश्वरौ उपमेयौ, सम्पृक्तौ नित्यसम्बद्धौ इति च साधारणधर्मः। नित्यसम्बद्धत्वं यथा वागर्थौ नित्यसम्बद्धौ तथा पार्वती परमेश्वरौ अपि नित्यसम्बद्धौ। अत्र सादृश्यं वर्ण्यते पार्वती परमेश्वराभ्यां, क्षम्यतां, वागर्थाभ्यां पार्वती परमेश्वरयोः सादृश्यं वर्ण्यते, अतः सादृश्यात् अत्र उपमा अलङ्कारः। अत्र इदमपि ध्येयमस्ति। वागर्थो इत्यत्र वाक्शब्दः स्त्रीलिङ्गशब्दः, अर्थशब्दश्च पुंलिङ्गे वर्तते। पार्वती परमेश्वर इत्यत्र पश्यतु, पार्वती स्त्रीलिङ्गशब्दः, परमेश्वरश्च पुंलिङ्गशब्दः। तर्हि उपमायां कालिदासस्य महच्चातुर्यं पश्यतु। सादृश्यवाचके शब्देपि तत्रापि लिङ्गभेदः सुस्पष्टः अस्ति। वाक् इत्यत्र स्त्रीलिङ्गः, अर्थ इत्यत्र पुंलिङ्गः। तथैव पार्वती परमेश्वर, तत्र शब्दार्थौ इति प्रयोगः अपि कर्तुं शक्यते, परन्तु शब्द अर्थ उभौ अपि पुंलिङ्गशब्दौ।
अतः तेन सम्यक् सादृश्यं न स्यात्। अतः अत्र लिङ्गसादृश्यमपि कविना कालिदासेन निरूपितम्। अतः उपमायां कालिदासस्य महत् चातुर्यमस्ति इति कारणादेव उपमा कालिदासस्य इति प्रसिद्धा सूक्तिः। उपमा कालिदासस्य, उपमानिरूपणे कालिदासस्य विलक्षणमेव चातुर्यम् अवलोक्यते इति अत्र ध्येयम्। एवं क्रमेण वयम् अन्वयः, अन्वयार्थः, सरलार्थः, तात्पर्यार्थः, व्याकरणविमर्शः, छन्दः, अलङ्कारश्च अस्माभिः ज्ञाताः। इमे विषयाः सर्वदा श्लोकव्याख्यानकाले निरूपणीयाः इत्यस्ति परम्परा। अनन्तरं द्वितीयः श्लोकः। तर्हि प्रथमेन श्लोकेन कालिदासः मङ्गलम् आचरितवान्। अधुना कालिदासः स्वविनम्रतां प्रदर्शयति। रघुवंशलेखने सः प्रवर्तते। तत् कार्यं कीदृशमस्ति, तत् कर्तुम् अयं योग्यः न वा इति स अयोग्यतां वर्णयति। अनेन वस्तुतः सः स्वस्य अहङ्कारं परिहरति। श्लोकं पश्यामः। कः श्लोकः अस्ति? क्व सूर्यप्रभो वंशः क्वचाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम् इत्यस्ति श्लोकः। तर्हि आदौ पदच्छेदं पश्यामः। किमस्ति? क्व सूर्यप्रभवः वंशः, क्व च अल्पविषया मतिः तितिर्षुः दुस्तरं मोहात् उडुपेन अस्मि सागरम्। अन्वयार्थम् अवलोकयामः। अन्वयार्थज्ञानेन श्लोकार्थोऽपि स्पष्टं स्यात्। किमुच्यते? सूर्यप्रभवः। सूर्यप्रभवः इत्यस्य कः अर्थः? सूर्याद् उत्पन्नः अथवा भास्कराद् उत्पन्नः, भास्करोत्पन्नः। वंशः, वंशः इत्युक्ते कुलं। क्व, कुत्र? नाम सूर्योत्पन्नः वंशः कुत्र अस्ति? अल्पविषया नाम अल्पज्ञानवती, मतिश्च नाम बुद्धिः च, क्व कुत्र? नाम मम मतिः, बुद्धिः कुत्र? पुनः रघुवंशं कुत्र? नाम रघुवंशं कुत्र अस्ति? मम बुद्धिश्च कुत्र अस्ति? नाम महदन्तरमस्ति इति भावः। तथापि मोहात्, लोभात्, उडुपेन, प्लवेन, नाम उडुप नाम लघुनौका, लघुनौकया, दुस्तरम् इत्युक्ते तरितुम् अशक्यं, सागरं समुद्रं, तितिर्षुः अर्थात् तरितुम् इच्छुः अस्मि भवामि। किमस्ति? अत्र कालिदासः दृष्टान्तेन स्वस्य कार्यस्य दुस्साध्यताम् अभिव्यञ्जयति। किं कथयति? कथयति यथा लघुनौकया सागरं तरितुं न शक्यते। सागरस्य कृते लघुनौका किमपि नास्ति। लघुनौकया तरितुं न शक्यते, तदर्थं महती नौका अपेक्षते। परन्तु लघुनौकया यथा समुद्रतरणम् अथवा सागरसन्तरणम् अशक्यं, दुस्साध्यं, तथा मादृशेन अल्पमतिमता तादृशस्य सूर्यवंशस्य वर्णनं दुस्साध्यम्, असम्भवप्रायमिति भावः। अत्र अस्मिन् श्लोके द्वौ को शब्दौ प्रयुक्तः अस्ति। द्वौ, क्व सूर्यप्रभवंशः, क्व अत्र एकः क्व शब्दः, अत्र च द्वितीयः। द्वौ कशब्दौ महदन्तरं सूचयतः, नाम कार्यस्य महदन्तरम् अस्ति। नाम मम बुद्धिः कुत्र अस्ति, सूर्यवंशस्य कुत्र अस्ति, वर्णनम् अशक्यं, मया कर्तुं न शक्यते, प्राय अहम् अस्य कार्यस्य कृते अयोग्यः अस्मि इति व्यञ्जयितुम् इच्छति कालिदासः। न वंशस्य अनेन रघुवंशस्य उत्कर्षता प्रतिपादिता भवति। वंशस्य उत्कर्षता प्रतिपादनेन च स्वप्रबन्धस्य रघुवंशस्यापि महत्त्वं वर्धते। सरलं कार्यं सर्वैः कर्तुं शक्यते, असाध्यं कार्यं क्रियते चेदेव खलु प्रसिद्धिः। तस्मादुच्यते प्रतिपाद्य महिम्ना च प्रबन्धो हि महत्तरः। प्रतिपाद्य महिम्ना एव, प्रतिपाद्यस्य विषयस्य महिम्ना एव प्रबन्धस्य महत्ता वर्धते। अनेन कालिदासः स्वस्य अयोग्यतां दर्शयित्वा स्व अहङ्कारं परिह्रियते। यद्यपि सः महाकविः अस्ति,
सः सुनिपुणः अस्ति, तथापि ये शिष्टाः भवन्ति ते आदौ कार्ये स्व अयोग्यतां प्रतिपाद्य तत्कार्यं सम्यक् प्रतिपादयन्ति। अयमेव शिष्टस्य गुणः भवति। अयं कालिदासोऽपि शिष्टः अस्ति, अतः सः स्वस्य अयोग्यतां प्रतिपाद्य एव तत्र प्रवर्तते। अयं कालिदासस्य एकः महान् गुणः, सः विनयः। तत्र अस्माकं प्रसिद्धः श्लोकः अस्ति, विद्या ददाति विनयं। कालिदासः विद्यावान् आसीत्, तस्मादेव सः विनयी, स्वस्य विनयं दर्शयति। अत्र यदहम् अस्य कृते योग्यः नास्मि, अस्य कार्यस्य कृते, अस्य प्रबन्धरचनस्य कृते, रघुवंशस्य वर्णनाय अहं योग्यः नास्मि, तथापि यथा लघुनौकया सागरसन्तरणं यथा क्रियते अहमपि तथैव करोमि, परन्तु वस्तुतः तत् असम्भवम् इत्यस्य अस्य श्लोकस्य तात्पर्यम्। अधुना व्याकरणविमर्शम् अवलोकयामः। तर्हि तत्र सूर्यप्रभवः इदमस्ति समस्तं पदं। तत् प्रभवः नाम प्रभवति अस्मात् इति प्रभवः नाम निमित्तम् अथवा कारणम् इत्यर्थः। तर्हि सूर्यः प्रभवः यस्य सः सूर्यप्रभवः, बहुव्रीहिसमासः। अल्पविषया, अल्पविषया नाम अल्पः विषयः यस्याः सा अल्पविषया, बहुव्रीहिसमासः। तितीर्षुः तरितुम् इच्छुः, सन् प्रत्ययः अनन्तरं सनशंसभिक्ष उः उ प्रत्ययः, तेन तितीर्षुः इति पदम् व्युत्पद्यते। एवमस्ति व्याकरणविमर्शः। अस्मिन् श्लोके प्रयुक्तं छन्दः अस्ति अनुष्टुप् अलङ्कारश्च निदर्शनम्। द्वितीयेन श्लोकेन स्वाहङ्कारं परिहृत्य अपि कालिदासस्य मनः न प्रसन्नम्, अतः अग्रिमेन तृतीयेन श्लोकेनापि स्वाहङ्कारं परिहरति। किं कथयति? कथयति मंदः कवियस पार्थी गमिष्याम्युपहास्यतां प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः इति कथयति। सः कविः नाम अयं कविः कालिदासः मंदः अस्ति। किमस्ति? मंदः अर्थात् मूढः अस्ति, मूर्खः अस्ति। तथापि कवियश प्रार्थी नाम कविकीर्ति अभिलाषी, काव्यं यशसे इति पूर्वमेव उक्तं। तर्हि यश प्रार्थयते, अतः मूर्खोऽपि कवियश प्रार्थी अस्ति नाम कविकीर्ति अभिलाषी अस्ति। अतः प्रांशुलभ्ये, प्रांशुलभ्ये इत्युक्ते उन्नतेन प्राप्ये फले, प्रांशुलभ्ये इत्युक्ते उन्नतेन जनेन प्राप्ये फले, फले इत्युक्ते फलविषये लोभात् मोहात् उद्बाहुः नाम उन्नतभुजः वामनः इव खर्वः इव उपहास्यतां गमिष्यामि, उपहास्यो भविष्यामि। तर्हि कालिदासः तत्र कथयति, दृष्टान्तेन कथयति। किं कथयति? यथा वामनः जनः, खर्वः जनः उन्नतेन जनेन लभ्यं यत् फलमस्ति, यत् फलं बहु दूरे अस्ति, उन्नते स्थाने अस्ति, तर्हि उन्नते स्थाने स्थितं फलं उन्नतेन जनेन एव लभ्यं भवति, वामनेन न लभ्यं भवति। तथापि वामनः यदि तं फलं प्राप्तुं यतते तर्हि सः यत्नः यथा उपहासाय भवति, तथा कवियश प्रार्थी मतिमता उत्तमेन जनेन लभ्यमस्ति कवियशः, मादृशः मन्दमतेः तत् कार्यं नास्ति, तथापि अहं तत् प्राप्तुं यत्नं करोमि। अतः वामनः यथा उपहास्यतां गच्छति अहमपि उपहास्यतां गच्छामि इति स्वस्य अयोग्यतां दर्शयति। वस्तुतः कालिदासः मन्दमतिः नास्ति, तथापि सः विनयेन एवं कथयति। पूर्वमेव उक्तं विद्या ददाति विनयं, तर्हि विनयमाहात्म्यं स्वस्य विनम्रतां दर्शयति अत्र कालिदासः। अत्र व्याकरणविमर्शः किमस्ति? कवियश प्रार्थी, कवेः यशः कवियशः, कवियशः प्रार्थयते इति कवियश प्रार्थी, उपपद तत्पुरुषः। प्रांशुलभ्ये, प्रांशुना लभ्यं प्रांशुलभ्यं, तृतीया तत्पुरुषः, तस्मिन् प्रांशुलभ्ये। अनन्तरम् उद्बाहुः, उद्बाहुः नाम उन्नमितः अथवा उत्तोलितः बाहुः यस्य सः उद्बाहुः, बहुव्रीहिसमासः। एवमस्ति व्याकरणविमर्शः। अस्मिन् श्लोके
अनुष्टुप् छन्दः उपमा च अलङ्कार। उपमा किमर्थं? सादृश्यं वर्ण्यते। कविः आत्मानं वामनमिव मन्यते। तर्हि उद्बाहु वामनः यथा उद्बाहुः भूत्वा लोभाद् यदा उद्बाहुः भवति तथा अयमपि कालिदासः उन्नतेन कविना अर्थात् उत्तमेन कविना लभ्यं यत् फलं तत् प्रार्थयते। तर्हि वामनः इव कविः कालिदासः इति सादृश्यवर्णनात् अत्र उपमालङ्कारः। चतुर्थेनापि श्लोकेन स्वस्य विनयं दर्शयितुं चतुर्थं श्लोकम् उपन्यस्यति। किं कथयति? अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मनोवज्रसमुत्कीर्णे सूत्रस्यैवास्ति मे गतिः। किं कथयति? अथवा इत्युक्ते अन्यस्मिन् पक्षे, नाम एतावता मम असाध्यं दुस्साध्यं कार्यं तथापि अहं कर्तुं यतमानः अस्मि इति वर्णयति। अधुना कथयति अथवा पूर्वसूरिभिः नाम प्राचीनकविभिः वाल्मीकिप्रभृतिभिः कृतवाग्द्वारे अर्थात् कृतकाव्यप्रवेशद्वारे तत्र मार्गः निर्मितः एव अस्ति। प्राचीनकविभिः तत्र प्रवेशद्वारं कृतमेव अस्ति। अस्मिन् अत्र वंशे कुले वज्रसमुत्कीर्णे अर्थात् वज्रविद्धे मणु रत्ने सूत्रस्य इव अर्थात् तन्तोः इव मे मम गतिः संचारः अस्ति वर्तते। अत्र कालिदासः कथयति अथवा वस्तुतः मया महान् यत्नः न करणीयः। किमर्थमिति चेत् प्राचीनकविभिः वाल्मीकिप्रभृतिभिः अत्र यत्नः कृतः एव वर्तते। तैः सर्वं वर्णितमेव विद्यते। तर्हि मया किं क्रियते न मया कालिदासेन किं क्रियते? तत्र कालिदासः एकं दृष्टान्तं दर्शयति। किं कथयति? यथा मणयः ये भवन्ति मणयः तेषु मणिषु यदि छिद्रं कृतमेव तिष्ठति तत्र सूत्रं यथा किं करोति? मणयः मणिन् ग्रथ्नाति। सूत्रं किं करोति? मणिन् ग्रथ्नाति केवलं। सः न मणौ छेदं कृतवान् न वा किमपि कृतवान्। सः केवलं मणिं धारयति, मणिधारणमात्रं करोति। क्लिष्टसाध्यम् अथवा असाध्यं यत् किमासीत् मणौ भेदनिर्माणं भेदकरणं मणिभेदनमासीत् दुस्साध्यं कार्यं तत्तु पूर्वसूरिभिः प्राचीनकविभिः कृतमेव वर्तते। अधुना सूत्रस्य यथा स्थितिः सूत्रं केवलं धारयति मणिं तथा अहमपि तत् मणिं वर्णितमेव विषयम् अहं ग्रथ्नामि मात्रं। मम तावदेव कार्यं। तेन पूर्वेषां कवीनां माहात्म्यं वर्णयति। तान् कवीन् प्रति श्रद्धाम् अभिव्यनक्ति कविः कालिदासः। स्वस्य कार्यं प्रति च स्वस्य कार्यस्य च असारतां निस्सारतां च दर्शयति। न मम बहु किमपि कार्यं नास्ति तस्मात् अहं महत् किमपि कार्यं न करोमि। पूर्वजाः कवयः एव सर्वं कृतवन्तः इति पूर्वसूरीन् प्रति स्वस्य श्रद्धां प्रकाशयति कविः कालिदासः। अत्र पूर्वसूरिभिः कृतः अत्र पूर्वसूरिभिः अत्र बहुवचनं यदस्ति तेन यथा पूर्वसूरीन् प्रति श्रद्धापि अभिव्यज्यते तथा अत्र बहुवचनेन वृत्तस्य अनेकग्रन्थाश्रयत्वमपि धन्यते। नाम रघुवंशस्य यद् वृत्तमस्ति तत् एकं ग्रन्थम् अवलम्ब्य नास्ति। कुतः इति चेत् रामायणे यद् वर्णनं विद्यते तत्र मुख्येन रामस्य वर्णनं विद्यते। तत्र पूर्वेषां दिलीपाजादीनाम् अथवा परेषां ये राजानः भवन्ति तेषां तथा वर्णनं न लभ्यते। पुनः अत्र यः रघुवंशे यः क्रमः अवलोक्यते सः क्रमः केवलं हरिवंशपुराणे यः क्रमः वर्तते नाम रामात् परं यः क्रमः तत् हरिवंशपुराणम् अवलम्ब्य कृतं वर्तते। तत्र अग्निपुराणेपि इमे राजानः वर्णिताः सन्ति परन्तु भिन्नक्रमेण इतोपि अधिकाः सन्ति। परन्तु कालिदासेन कश्चन भिन्नः क्रमः आश्रितः सः क्रमः हरिवंशपुराणे वर्तते। पुनः रामात् परं तथा पूर्ववर्ती रामायणम् अवलम्ब्य हरिवंशपुराणम् अवलम्ब्य पुनः अग्निपुराणम् अवलम्ब्य अयं ग्रन्थः प्रणीतः वर्तते।
अतः अस्य वृत्तस्य अनेकग्रन्थाश्रयत्वं ध्वन्यते केन श्लोकेन तत्र केन वचनेन पूर्वसुरिभिः अत्र यद् बहुवचनं प्रयुक्तं तेन बहुवचनेन अस्य रघुवंशमहाकाव्यस्य विषयः एकग्रन्थाश्रितः नास्ति अपितु अनेकग्रन्थाश्रितः अस्ति इति ध्वनयति कविः। इदमस्ति अस्य श्लोकस्य तात्पर्यम्। पूर्वसुरिभिः इत्युक्ते पूर्वे सुरयः, अत्र कर्मधारया समासः। वज्रसमुत्कीर्णे, वज्रेण समुत्कीर्णं वज्रसमुत्कीर्णं, तस्मिन् वज्रसमुत्कीर्णे, वज्रेण समुत्कीर्णे अत्र तृतीयतत्पुरुषसमासः। अस्मिन् श्लोके किं छन्दः प्रयुक्तमस्ति? अनुष्टुप् छन्दः प्रयुक्तमस्ति। अलङ्कारः उपमा अलङ्कारः। किमर्थम्? अत्र मणिना साकं वंशस्य सादृश्यं, वज्रेण साकं पूर्वसूरीणां, पुनः सूत्रस्य सादृश्यमस्ति गतिः, कालिदासस्य यः गतिः अस्ति वाग्द्वारः तेन साकम् अत्र सादृश्यं वर्णयति, सूत्रस्य इव गतिः अस्ति, अतः सादृश्यं वर्ण्यते, अतः सादृश्यवर्णनात् अत्र उपमालङ्कारः। एवं प्रथमश्लोकेन मङ्गलमाचार्य श्लोकत्रयेन स्वविनयं प्रदर्श्य अधुना रघुवंशीय नृपाणां गुणान् वर्णयति कविः कालिदासः। तत्र पञ्चमः श्लोकः किमस्ति? सोऽहमाजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् इति। अस्य श्लोकस्य पदच्छेदमादौ पश्यामः। सः अहम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। अत्र विशेषणचतुष्टयेन कालिदासः रघुवंशीयान् वर्णयति। कानि तानि विशेषणानि? आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् इति। अत्र अग्रे रघूणाम् अन्वयं वक्ष्ये इति नवमे श्लोके लभ्यते। तद्दलम् अत्र अध्याहार्यम् अन्वयाय। तर्हि समग्रम् अन्वयः कथं भवति? सः अहम् आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् रघूणाम् अन्वयं वक्ष्ये। किं कथयति? अन्वयार्थं पश्यामः। सः नाम तादृशः अहं कालिदासः। कीदृशः? मन्दमतिः अहं कालिदासः। आजन्मशुद्धानाम् इत्युक्ते जन्मतः पवित्राणां, ये जन्मतः एव शुद्धाः सन्ति, पवित्राः सन्ति, तेषां, पुनः आफलोदयकर्मणां नाम फलप्राप्तिपर्यन्तं कर्म कुर्वाणानां, यावत्पर्यन्तं फलप्राप्तिर्न भवति तावत्पर्यन्तं कार्यं कुर्वन्ति। न फलं न प्राप्तम् इति कार्यं परित्यक्तम् इति नास्ति। यावत् न लभ्यते तावत् तस्य कार्यस्य त्यागः न क्रियते। इदमस्ति वैशिष्ट्यं। तृतीयं किमस्ति? आसमुद्रक्षितीशानां नाम समुद्रपर्यन्तं पृथ्वीपालकानां, येषां साम्राज्यं कियत्पर्यन्तमासीत्? समुद्रपर्यन्तमासीत्। नाम अन्ये राजानः नासन् इति भावः। आनाकरथवर्त्मनाम् इत्यस्य भावः अस्ति स्वर्गपर्यन्तं, नाकशब्दस्य अर्थः अस्ति स्वर्ग, स्वर्गपर्यन्तं रथमार्गः अस्ति येषां तेषां। तर्हि स्वर्गपर्यन्तं गमनमासीत्, नाम स्वर्गेन साकमपि सर्गेपि गमनागमनम् एतेषाम् आसीत्, साक्षात् गमनागमनमेव आसीत्। तादृशानां रघूणां, रघुवंशोत्पन्नानां, रघुकुलानां राज्ञाम् अन्वयं नाम वंशं वक्ष्ये, कथयिष्यामि। तेषां कुलानाम् अन्वयं वंशम् अहं वक्ष्ये, कथयिष्यामि, वर्णयिष्यामि इति भावः। अत्र कालिदासः विशेषणचतुष्टयेन रघुवंशीयानां महद्गुणं दर्शितमस्ति। आजन्मशुद्धानां, जन्मतः एव पवित्राः आसन्ति। एतेन किं भवन्ति? ते गर्भाधानादि समस्तसंस्कारसम्पन्नाः आसन् इति वर्ण्यते। आफलोदयकर्मणाम् इत्यनेन रघुवंशीयानां धैर्यबलं वर्ण्यते। रघुवंशीयानां कियत् धैर्यम् आसीत्, यावत्पर्यन्तं फलप्राप्तिर्नास्ति तावत्पर्यन्तं कार्यं न त्यजति।
वयं किं कुर्मः, यत्किञ्चित् कार्यं बहु आरम्भामहे, वयं बहु कार्यं प्रारम्भामहे, परन्तु तस्य समाप्तिं भवतु वा न भवतु, यदि अधिकश्रमः भवति तत् कार्यं परित्यज्य अन्यत् कार्यं अन्येषु कार्येषु मग्ना भवामः। परन्तु रघुवंशीयाः इत्थं न सन्ति। ते यस्मिन् प्रवर्तते तत् परिसमाप्य एव निवर्तते, ततः पूर्वं न निवर्तते। एतेन धैर्यबलं द्वाधन्यते। अनन्तरम् आसमुद्रक्षितीशानाम् इत्यनेन तेषां साम्राज्यसीमा वर्ण्यते। तेषां बाहुबलं कीदृशम् आसीत्, तेषां प्रजापालनं कीदृशम् आसीत्। ये अन्ये राजानः एव नासन्, तेषां तथा बलम् आसीत् येन आसमुद्रक्षितीशं तेषां साम्राज्यं समुद्रपर्यन्तं विस्तृतम् आसीत्। आनाकरथवर्त्मनाम् इत्यनेन तेषां मैत्रीबलमपि वर्णयति। स्वर्गे गमनागमनम् आसीत्, नाम स्वर्गस्य राजा इन्द्रेण साकम् एतेषां मैत्री आसीत् इति ध्वनितं भवति। तेन एतेषां मित्रबलमपि दर्शितं भवति। अत्र प्रयुक्तानां शब्दानां व्याकरणविमर्शं पश्यामः। आजन्म शुद्धानाम्, आजन्मनः इति आजन्म अव्ययीभावसमासः, आङ्मर्यादा विविध्योः इत्यनेन। आजन्म शुद्धाः, आजन्म शुद्धा शुभशुभा समासः, तेषाम् आजन्म शुद्धानां। फलानाम् उदयः फलोदयः, आफलोदयात् आफलोदयम्, आफलोदयं कर्म येषां ते आफलोदय कर्माणः, बहुब्रीहि समासः। आसमुद्रक्षितीशानाम्, आसमुद्रात् इति आसमुद्रम् अव्ययीभावसमासः। आसमुद्रं क्षितीशाः, आसमुद्रं क्षितीशाः नाम क्षितेः ईशः क्षितीशः, ते क्षितीशाः। तर्हि आसमुद्रं क्षितीशाः, आसमुद्रक्षितीशाः, तेषाम् आसमुद्रक्षितीशानाम्। आनाकरथवर्त्मनाम्, आनाकात् आनाकं, रथवर्त्म इत्युक्ते षष्ठीतत्पुरुषः, रथानां वर्त्म रथवर्त्म। तर्हि आनाकं रथवर्त्म येषां ते आनाकरथवर्त्मनः, तेषाम् आनाकरथवर्त्मनाम् इति बहुब्रीहि समासः। इदमेव वर्णनं चलति षष्ठेऽपि श्लोके। किमुच्यते, यथाविधि हुताग्नीनां यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनाम् इति। अत्रापि विशेषणचतुष्टयेन रघुवंशीयानां महद्वैशिष्ट्यं ध्वन्यते कालिदासेन। अन्वयार्थं पश्यामः। किमस्ति, सः अहं, पूर्वास्मात् अनुवर्तते, सः अहं, तादृश अहं कालिदासः मन्दमतिरहं, यथाविधि हुताग्नीनां नाम विधिपूर्वकं होमं कुर्वतां, विधिपूर्वकं होमं कुर्वन्ति स्म। गार्हस्थ्य जीवन यत् करणीयं, प्रतिदिनं यत् होम करणीयम्, अग्निशयनं करणीयं, तद् विधिपूर्वकं कुर्वन्ति स्म, यथेच्छं न। यथा कामार्चितार्थिनां, यथाभिलाषं याचकानां सत्कारं कुर्वतां, याचकाः यथा अभिलषति तथैव तेषां सत्कारः भवति, तादृशानां रघुवंशीयानां। यथापराधदण्डानाम्, अपराध अनुसारेण दण्डं प्रदातॄणां, येषां तत् अपराधः गुरुः अस्ति, दण्डोऽपि गुरुदण्डः, लघु अपराधः दण्डोऽपि लघुः। तर्हि यथापराधम् अपराधानुसारेण दण्डं प्रदातॄणां रघुवंशीयानां। पुनः यथा कालप्रबोधिनां नाम यथा समयं प्रबोधनशीलानां, नाम यत् समये यत् कार्यं करणीयं तस्मिन् समये एव ते तत् कार्यं कुर्वन्ति इति भावः। तादृशानां रघूनाम् अन्वयं वक्षे, रघूनाम् अन्वयं वक्षे नवमात् श्लोकात् तत्र अध्याह्रियते। तादृशानां रघुवंशीयानां वर्णनमहं करिष्यामि। कः? कालिदासः। अस्मिन् श्लोके यथाविधि हुताग्नीनाम् इत्यनेन रघुवंशीयानां धर्मवीरता प्रदर्श्यते। ते राजानः आसन्, अतः ते धर्मं विधिपूर्वकं ते पालितवन्तः। यतोहि राजा यदि सम्यक् धर्मपरिपालनं करोति तदनुसृत्य प्रजाः अपि तथैव कुर्वन्ति। अतः ते धर्मवीराः आसन्। ते केवलं युद्धजयम् इत्यादिकमेव कुर्वन्ति स्म, धनार्जनं कुर्वन्ति स्म इति न, अपि तु धर्ममपि सम्यक् परिपालयति स्म।
यथा कामार्चितार्थिनाम् अनेन तेषां दानवीरता अभिव्यज्यते। याचकाः यावत् याचते तावदेव तेन तेषां सन्तोषः एतैः क्रियते। ब्राह्मणः दरिद्रः यः कश्चित् यत्किञ्चित् प्रार्थयति विमुखतां तेषां प्रतिकारं न करोति, न ददामि इति न करोति, परन्तु यथा प्रार्थ्यते तथैव तेषां कृते प्रदानम् एतैः क्रियते। यथापराधदण्डानाम् अनेन रघुवंशीयानाम् उत्तमशासकत्वं धन्यते। तत्र उच्यते अर्थशास्त्रे यद् दण्डः सम्यक् प्रणेतव्यः। यदि गुरुदण्डः अस्ति तर्हि तत्र गुरुदण्डः प्रयोक्तव्यः, लघुदण्डश्चेत् लघुदण्डः प्रयोक्तव्यः। यदि अतिदण्डः प्रयुज्यते, यदि दण्डः नाम अपराधः लघु अस्ति, दण्डः यदि गुरुः दीयते तर्हि राजविरोधः भवति। यदि दण्डः अपराधः महान् अस्ति वा गुरुः अस्ति, दण्डः लघु दीयते, तेन तत्र राजां प्रति भयं न भवति, तेन राज्ये मात्सन्यायं सञ्जायते। परन्तु यथापराधदण्डानां यथा अपराधः अस्ति तथैव दण्डः, तेन एतेषाम् उत्तमशासकत्वमपि ध्वनितं भवति। यथाकालप्रबोधिनाम् इत्यनेन रघुवंशीयानां सदा जागरूकता प्रतिपाद्यते। अत्रापि व्याकरणविमर्शं पश्यामः। विधिम् अनतिक्रम्य यथाविधि हुताः अग्नयः यैः ते यथाविधि हुताग्नयः बहुब्रीहि समासः तेषां यथाविधि हुताग्नीनां। यथा कामार्चितार्थिनां कामम् अनतिक्रम्य यथा कामम् अर्चिताः यथा कामार्चिताः। यथा कामम् अर्चिताः अर्थिनः यैः ते यथा कामार्चितार्थिनः तेषां यथा कामार्चितार्थिनां। यथापराधदण्डानाम् अपराधम् अनतिक्रम्य यथापराधम् अव्ययीभाव समासः। यथापराधं दण्डः यथापराधं दण्डः यथापराधदण्डः। यथाकालप्रबोधिनां यथा कालम् अनतिक्रम्य यथा कालं प्रबोधिनः यथा कालप्रबोधिनः सुप्सुपा समासः। एवमस्ति अत्र व्याकरणव्युत्पत्तिः। अस्मिन् श्लोके अनुष्टुप् छन्दः। अस्मिन्नपि श्लोके रघुनृपाणां गुणं वर्णयति कविः। किं कथयति? त्यागाय संहृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। अत्रापि पञ्चमात् श्लोकात् सः अहम् इति अनुवर्तते। पुनः नवमात् श्लोकात् रघूणाम् अन्वयं वक्ष्ये इति अध्याह्रियते। तेन किं भवति? सः अहं त्यागाय संहृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां रघूणाम् अन्वयं वक्ष्ये। स अहं नाम तादृशः मन्दमतिः कविः कालिदासः क्षम्यताम्, तादृशः मन्दमतिः कविः कालिदासः त्यागाय इत्युक्ते दानाय संभृतार्थानां धनस्य संग्राहकानां नाम सञ्चितार्थानां सत्याय इत्युक्ते सत्यरक्षायै मितभाषिणाम् अल्पभाषणशीलानां यशसे कीर्तये विजिगीषूणां विजयम् इच्छतां प्रजायै अर्थात् संतानाय गृहमेधिनां गृहस्थाश्रमं प्रविशतां रघूणाम् अन्वयं वक्ष्ये। अत्र गार्हस्थ्याश्रमस्य केचन धर्माः सम्यक् वर्ण्यन्ते। रघुवंशीयाः संवृतार्थाः आसन् नाम सञ्चितार्थाः आसन्। ते अर्थस्य सञ्चयं कुर्वन्ति स्म, सङ्ग्रहं कुर्वन्ति स्म। किमर्थं? धनवर्धनार्थं न, अपि तु त्यागाय दानाय सत्पात्रे प्रदानं यथा स्यात् तदर्थं दानाय धनसङ्ग्रहः क्रियते। सत्याय मितभाषिणां ते मितं भाषन्ते स्म, परिमितं भाषन्ते। किमर्थं परिमितं भाषन्ते? स्वल्पं भाषन्ते। सत्याय सत्यरक्षायै यदि बहु जल्पति तर्हि तत्र मिथ्या अवश्यं प्रविशति। अतः मिथ्या मां वदेम इत्येतदर्थं ते सर्वदा मितं वदन्ति स्म, मितं भाषन्ते स्म। अतः सत्याय मितभाषिणां यशसे विजिगीषूणां तेषां जयेच्छा आसीत्, ते युद्धं कुर्वन्ति स्म,
परन्तु परपीडनाय न, धनादि अपहरणाय अपि न, अपितु यशसे कीर्तिलाभाय, कीर्तिमात्रं, तत्र एवं प्रतिहिंसा ईर्षा असूया इत्यादिकं किमपि नास्ति, केवलं यशो निमित्तं ते युद्धं कुर्वन्ति स्म। प्रजायै गृहमेधिनां, ते गृहस्थाश्रमं प्रविशन्ति स्म, ते विवाहं कुर्वन्ति स्म, किमर्थं? प्रजायै, सन्तानायै। अत्र उपनिषदि उच्यते प्रजातन्तुं मा व्यवच्छेत्सीः, प्रजातन्तोः विच्छेदः न स्यात्, अतः सन्तानोत्पत्ति यथा स्यात् तदर्थमेव ते गृहस्थाश्रमं प्रविशन्ति स्म, न तु कामोपभोगार्थम् इति अत्र बोध्यम्। एवं अर्थसंग्रहः त्यागाय करणीयः, सत्यरक्षणं करणीयं चेत् स्वल्पं कथनीयं, गृहस्थाश्रमं सन्तानाय एव प्रविष्टव्यं, न कामोपभोगार्थम् इति गृहस्थाश्रमं प्रति अथवा गृहस्थाश्रमिणं प्रति संदिशति महाकविः कालिदासः। अष्टमे श्लोके किमुच्यते? अष्टमे श्लोके रघुवंशीयानां चतुराश्रमं वर्णयति कविः। किं कथयति? शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगिनान्ते तनुत्यजाम्। अन्वयं पश्यामः, अन्वयार्थं पश्यामः। सः अहं कालिदासः, नाम तादृशः मन्दमतिः कालिदासः, शैशवे बाल्ये अभ्यस्तविद्यानां नाम अधीतशास्त्राणां, यौवने तारुण्ये विषयैषिणाम् इत्युक्ते भोगस्य इच्छुकानां, वार्धके अर्थात् वृद्धत्वे मुनिवृत्तीनाम् इत्युक्ते वानप्रस्थाश्रमीणां, तथा च अन्ते शरीरत्यागसमये योगेन परमात्मनः ध्यानेन तनुत्यजां शरीरत्यागिनां रघूणाम् अन्वयं वक्षे। अस्मिन् श्लोके कविः कालिदासः भारतीय सनातन परंपरायाः यत् अन्यतमं रत्नमस्ति चतुराश्रम व्यवस्था, तां व्यवस्थां वर्णयति। रघुवंशीयाः कथमासन्? ते शैशवे अभ्यस्तविद्याः, नाम वार्धक्ये ते ब्रह्मचर्याश्रमं सम्यक् परिपालयन्ति स्म, विद्याध्ययनं कुर्वन्ति स्म। यौवने आदौ भवति ब्रह्मचर्याश्रमः, अनन्तरं भवति गृहस्थाश्रमः। यौवने विषयैषिणां, विषयेच्छै गृहस्थाश्रमीणां यद् यत् करणीयं तत्सर्वं ते कुर्वन्ति स्म। अनन्तरं किं कुर्वन्ति स्म? तर्हि ब्रह्मचर्याश्रमः, अनन्तरं गृहस्थाश्रमः, अनन्तरं वानप्रस्थाश्रमः। वार्धके मुनिवृत्तीनां ते मुनिवृत्तिम् आचरन्ति स्म, न वानप्रस्थाश्रमः। अनन्तरं ब्रह्मचर्यं, गार्हस्थ्यं, वानप्रस्थः, सन्यासः, अनन्तरं योगेनान्ते तनुत्यजाम्, अन्ते ते तनुं त्यजन्ति स्म। केन? योगेन। योगो नाम चित्तवृत्तिनिरोधः, परमात्मनः ध्यानेन ते स्वदेहं त्यजन्ति स्म, नाम तेषां मोक्षः भवति इति संसूच्यते। ते चतुराश्रमं सम्यक् परिपालयन्ति स्म। बाल्ये ब्रह्मचर्याश्रमः, यौवने विषयभोगः यथा करणीयः, अनन्तरं मुनिवृत्तिः न वानप्रस्थाश्रमः, अनन्तरं सन्यासजीवनं परिपाल्य योगेन तनुं त्यजन्ति स्म, तेन तेषां मोक्षः भवन्ति स्म, मोक्षः भवति इति सूचितो भवति। अनेन चतुराश्रमव्यवस्था सम्यक् ध्वनिता भवति। इयमेव परम्परा गृहस्थाश्रमिभिः स्वजीवने अवलम्बनीया इत्यपि पाठकानां कृते सन्देशः। तर्हि एतादृशानां रघुवंशीयानां ये सम्यक् भारतीय सनातन परंपरां रक्षितवन्तः, पालितवन्तः, तादृशानां रघूणाम् अन्वयं वक्षे महाकवि कालिदासः वक्तुम् इच्छति। कः? कविः कालिदासः। अभ्यस्त विद्यानाम्, अत्र कः समासः? अभ्यस्ता विद्या यैः ते अभ्यस्त विद्याः, मुनिवृत्तीनां, मुनेः वृत्तिः मुनिवृत्तिः, तेषां मुनिवृत्तीनाम्। एवमस्ति व्याकरणविमर्शः, छन्दः अनुष्टुप् छन्दः। अग्रे अयं नवमो श्लोकः। पूर्वस्मिन् रघूणाम् अन्वयं वक्षे अत्र अस्ति, पूर्वत्र यत्र सर्वम् अध्याहृतम्। अधुना किमुच्यते? रघूणामन्वयं वक्षे तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः।
सः अहं पूर्वतः अध्याह्रियते सः अहं नाम तादृशमन्दमती अहं कालिदासः तनुवाग्विभावः नाम अल्पवाक्सम्पत्तिवान् अहं मन्दमती अतः मम तत्र बहुवाक् नास्ति अपि तु अल्पवाक् अस्ति मम सम्पत्तिः अल्प अस्ति मम शब्दज्ञानं बहु नास्ति शब्दार्थपरिज्ञानं बहु अधिकं नास्ति मम परिधिः न्यूना एव अस्ति तथापि किमस्ति तद्गुणैः रघुवंशीयाणां गुणैः कर्णं श्रोत्रम् आगत्य प्राप्य चापलाय चाञ्चल्याय प्रचोदितः प्रेरितः सन् रघूणाम् अन्वयं वक्षे रघुवंशीयाणां प्रबन्धं कथयिष्यामि वंशं वर्णयिष्यामि यद्यपि अहं जानामि अहम् अल्पवाक् सम्पत्तिवान् अस्मि मम शब्दार्थपरिज्ञानं तावत् नास्ति तथापि तेषां महात्मनां गुणराशिभिः तथा अहं प्रेरितः येन अहं चापलाय प्रचोदितः चापलाय नाम चाञ्चल्याय नाम अविमृश्यकारित्वं वर्ण्यते अनेन चापल्येन नाम अविमृश्यकारित्वम् अहं जानामि अहं न पारयामि तथापि अहं प्रवर्तितः अस्मि किमर्थं तेषां गुणैः अहं प्रचोदितः अस्मि तेषां गुणविभागः तथा अस्ति येन अहं जाननपि स्वयोग्यतां जाननपि अहं प्रवर्तितः अस्मि अनेन रघुवंशीयानां महात्म्यं ध्वनितं भवति कालिदासस्य विनयः अपि प्रदर्शितः भवति यद्यपि कालिदासः योग्यः अस्ति तथापि बारं बारं सः कथयति अहम् अयोग्यः अस्मि अहम् अल्पवाक् सम्पत्तिवान् अस्मि यद्यपि सः अल्पवाक् सम्पत्तिवान् नास्ति सः वाग्देवता अवतारभूतः इत्युच्यते तथापि स्वविनयेन कथयति अहम् अल्पवाक् सम्पत्तिवान् अस्मि तथापि अहं तेषां गुणश्रवणेन प्रेरितः अस्मि तस्मात् अहम् अत्र प्रवर्ति इति कालिदासः वर्णयति अनन्तरं दशमः श्लोकः ततः पूर्वम् इदं ज्ञातव्यम् अस्ति किमस्ति तत्र साहित्यदर्पणे कश्चन श्लोकः अस्ति छन्दोबद्ध्यं पद्यं तेन मुक्तेन मुक्तकं दाभ्यां तु युग्मकं सान्दानतीकं त्रिभिरिष्यते कलापकं चतुर्भिश्च पंचभिः कुलकं मतम् अस्य वर्णनाय अस्य श्लोकस्य वर्णनम् अधः कृतं वर्तते ततः पूर्वं परं किञ्चित् पश्यामः अत्र पश्यतु इमे पञ्चश्लोकाः कुत्र अन्वेति अत्र अन्वेति रघूणाम् अन्वयं वक्षे पञ्चानामपि श्लोकानाम् अत्रैव एकस्यामेव क्रियायाम् अन्वयः वक्षे इत्यत्र तर्हि पञ्चश्लोकाः कुत्र अन्वेति वक्षे इति क्रियायाम् अन्वेति इदमेव कुलकम् इत्युच्यते किमर्थमिति चेत् पूर्वं पश्यामः तत्र उच्यते एकेन एव श्लोकेन वाक्यस्य समाप्तिः भवति चेत् तद् मुक्तकम् इत्युच्यते यदि एकेन श्लोकेन यद् वक्तुम् इच्छति तस्य यदि समाप्तिर्भवति तर्हि तद् मुक्तकम् अनन्तरं किमुच्यते द्वाभ्यां समाप्तिबोधकक्रियान्वये परस्पर एकवाक्यतापन्नाभ्यां पदाभ्यां युग्मकम् यदि श्लोकद्वयेन एकमेव समाप्तिबोधकक्रिया अस्ति एका एव अस्ति तस्यामेव क्रियायां यदि अन्वयः द्वयोः श्लोकयोः एका क्रिया तत्र यदि अन्वयः तर्हि तद् युग्मकम् इत्युच्यते यदि त्रिभिः एकत्र अन्वयः तर्हि तद् सान्दानतिकम् इत्युच्यते चतुर्भिः यदि एकत्र एकस्मिन् समाप्तिबोधकक्रियान्वयः यदि अस्ति एकस्यामेव क्रियायां यदि अन्वयः अस्ति तर्हि तत् कलापकम् इत्युच्यते यदि पञ्चभिः इत्युक्ते नाम पञ्चानां श्लोकानां यदि एका एव समाप्तिबोधकक्रिया भवति तर्हि तस्मिन् क्रियान्वये सति तत् कुलकम् इत्युच्यते किमुच्यते कुलकम् अत्र पञ्च इत्युक्ते पञ्च तथा न्यूनं न षड्भिरपि चेत् कुलकं सप्तभिरपि चेत् कुलकं दशभिरपि चेत् कुलकम् अतः अन्यत्र काव्येषु दशभिः यत्र एका क्रिया अस्ति तत्रापि कुलकम् इत्युच्यते तर्हि अत्र पञ्चश्लोकाः वर्तन्ते तेषाम् एकत्रैव अन्वयः वक्षे इत्यत्रैव अन्वयः एका एव समाप्तिबोधिका क्रिया अस्ति तस्याम् अन्वयः अतः इदम् अलङ्कारशास्त्रे कुलकम् इत्युच्यते अनन्तरं दशमश्लोकः किमस्ति तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हें न संलक्ष्यते ह्यग्नो विशुद्धिष्यामि कापि वा अस्य अन्वयार्थः किमस्ति तं सन्तः तं नाम रघुवंशनामकं प्रबन्धं
सदसद्व्यक्तिहेतवः गुणदोषविभागकर्तारः कः गुणः कः दोषः तयोः विवेकं ये कर्तुं पारयन्ति ते सन्तः विद्वांसः श्रोतुम् आकर्णयितुम् अर्हन्ति योग्याः भवन्ति हि यतः हिम्नः नाम सुवर्णस्य स्वर्णस्य विशुद्धिः नाम निर्दोषरूपम् अथवा श्यामिका नाम लोहान्तरसंसर्गात्मकः दोषः अपि वा अग्नौ वह्नौ एव संलक्ष्यते सन्दृश्यते। अस्मिन् श्लोके कालिदासः रघुवंशपठने कः अधिकारी इति वर्ण्यते। रघुवंशपठने कः अधिकारी तद् दृष्टान्तपूर्वकं वर्णयति कालिदासः। कथयति यथा अग्नौ स्वर्णं दुष्टं वा अदुष्टं वा स्वर्णं दुष्टम् अदुष्टं वा तत्र दोषः अस्ति न वा तत्र लोहान्तर संसर्गः अस्ति न वा कुत्र अवलोक्यते कुत्र सन्दृश्यते अग्नौ एव लक्ष्यते यतोहि अग्निः निष्पक्षपातः अस्ति तर्हि निष्पक्षपातेन वह्निना एव निर्णेतुं शक्यते यत् इदं सुवर्णं दुष्टम् अथवा अदुष्टं। तथा सदसद्व्यक्तिहेतवः ये सन्तः भवन्ति ते एव जानन्ति किं सत् किम् असत् किं सत्काव्यं किम् असत्काव्यं किम् उत्तमं काव्यं किम् अधमं काव्यं। तर्हि उत्तम अधम विचारः केन कर्तुं शक्यः सद्भिरेव कर्तुं शक्यः। अतः सन्तः एव इदं काव्यं श्रोतुं पठितुम् अर्हन्ति इति कालिदासः ध्वनयति। नाम अस्य काव्यस्य उत्कृष्टतां वा अधमतां वा यत्किञ्चित् विचारयितुं कः योग्यः सन्तः ये सदसद्व्यक्तिहेतवः सन्ति ये सम्यक् जानन्ति येषां विवेकः अस्ति किं सत् किम् असत् ते एव अस्य काव्यस्य पठने अधिकारी इति वर्णयति। नाम अनेन श्लोकेन कविः सन्तः प्रार्थयन्ति यद् भवन्तः अस्य काव्यस्य उत्तमत्वम् अधमत्वं वा भवन्तः विचारयन्तु प्राज्ञाः एव एतत् कार्ये अर्हाः सन्ति इति वर्णयति। एतादृशमुक्तिः कालिदाससाहित्ये अन्यत्रापि उपलभ्यते। कालिदासः एतादृशेन श्लोकेन सर्वत्रैव स्वस्य माहात्म्यं दर्शितं वर्तते। यथा अभिज्ञानशाकुन्तले किम् उक्तम् आपरितोषाद् विदुषां न साधु मन्ये प्रयोगविज्ञानं यावत्पर्यन्तं विदुषां परितोषः न भवति सन्तोषः न भवति तावत्पर्यन्तम् इदं प्रयोगविज्ञानं सम्यक् अस्ति न वा इति ज्ञातुं न शक्यते। प्रयोगविज्ञानं वस्तुतः सूत्रधारदृष्ट्या परन्तु कविदृष्ट्या किमस्ति यत् काव्यं यत् नाटकं प्रणीतमस्ति तत् सम्यक् अस्ति न वा तत्र प्रमाणं के विदुषः विद्वांसः नाम सदसद्व्यक्तिहेतवः ये विद्वांसः सन्तः ते एव। एतादृशं मालविकाग्निमित्रेपि अवलोक्यते किमस्ति उपदेशं विदुःशुद्धं सन्तस्तमुपदेशिनः श्यामायते नयुष्मासु यः काञ्चनमिव अग्निषु अयमेव भावः अत्र अनुकृतः विद्यते। कुत्र मालविकाग्निमित्रे। तर्हि एतादृशी प्रार्थना अन्यासु अपि कालिदासकृतिषु अवलोक्यते इति अस्माभिर्दृष्टम्। अत्र सदसद्व्यक्तिहेतवः सत् च असत् च सदसत् सदसतोः व्यक्तिः सदसद्व्यक्तिः सदसद्व्यक्तेः हेतवः सदसद्व्यक्तिहेतवः इति षष्ठीतत्पुरुषसमासः। एवमस्ति व्याकरणविमर्शः। अत्र प्रयुक्तं छन्दः अस्ति अनुष्टुप् अलङ्कारश्च प्रतिवस्तु उपमा। एवम् एतावता पाठेन वयम् इमे विषयाः अस्माभिः ज्ञाताः। के ते विषयाः कविपरिचयः रघुवंशपरिचयः काव्यप्रयोजनानि इमे विषयाः ज्ञाताः। विघ्नविघाताय ग्रन्थादौ पार्वतीपरमेश्वरनमस्कारात्मकं मङ्गलाचरणं कृतं तदपि अवलोकितम्। रघुवंशरचनायां स्वस्य असामर्थ्यप्रकटनेन विनम्रताप्रदर्शनमपि कालिदासेन कृतं 3 श्लोकैः। अनन्तरं यद्यपि नवमेपि श्लोके तस्य विनम्रताप्रदर्शनमपि वर्तते। अनन्तरं पंचमेन षष्ठेन सप्तमेन अष्टमेन नवमेन च श्लोकेन रघुवंशीय नृपाणां तेन गुणवर्णनं विहितमस्ति। अनन्तरं दोषगुणयोः यथार्थरूपेण समीक्षकाः प्राज्ञाः एव रघुवंशपाठे अधिकारिणः इति दशमेन श्लोकेन रघुवंशपठने कः अधिकारी इति निरूपितं वर्तते।
एवं समासेन 10 श्लोकाः व्याख्याताः। सर्वेभ्यः नमो नमः। तत्र संयोजकेभ्यः सर्वेभ्यः हार्दिकाः धन्यवादाः। विशेषतः मद्गुरुभ्यः डॉक्टर राकेशदास महोदयेभ्यः धन्यवादान् विनिवेद्य अत्रैव विरमामि। नमो नमः। यदि भवतां काचन शंका स्यात् तर्हि भवन्तः अस्याम् ईमेल् अस्मिन् सङ्केते भवन्तः मेल् कर्तुं शक्नुवन्ति। तत्र यथाशक्ति उत्तरं प्रयच्छामि। सर्वेभ्यो नमो नमः। इयं व्याख्यानपरम्परा इतोपि अग्रे सम्यक् गच्छतु। समेषां मङ्गलं भवतु। सर्वे सन्तु निरामयाः। नमो नमः।